अथ अष्टमोऽध्यायः। सूत उवाच अदो दिने तृतीये च धृतराष्ट्रस भूपतिः दावाग्निना वने दग्धः सभार्यकुन्दिसंयुतः सञ्जयतीर्थयात्रायां गदस्त्यक्त्वा महीपतिं श्रुत्वा युधिष्ठिरो राज नारादा दुःखपाप्तयान् षष्टिक्षेतगते वर्षे कौरवाणां क्षयात् पुनः प्रभासे यादवा सर्वे विप्रशापाक्षयं गदाका ते पीत्वा मदिरां मत्ताः कृत्वा युद्धं परस्परं क्षयं प्राप्ता महात्मनः पश्यदो रामकृष्णयोः देहं तद्याजरामस्तु कृष्णकमललोचनः व्याधबाणहतः शापं पालयन् भगवान् हरिः वसुदेवस्तु तच्छ्रुत्वा देहत्यागं हरेरथा जगौ प्राणान् शुचीं कृत्वा चित्ते श्रीभुवनेश्वरीम् अर्जुनस्तु ततो गत्वा प्रभासे चादिदुःखितः संस्कारं तत्र सर्वेषां यदा योग्यं चकारः समीक्षादहरेर्देहं कृत्वा काष्ठस्य सञ्चयम् अष्टाभिसखपत्नीभिर्दाहयामास पार्थिवः देहं रामस्य रेवत्या सखद्दग्ध्वा विभासवौ अर्जुनो द्वारकामेत्य पुरा निष्क्रामयञ्जनम् पुरी सा वासुदेवस्य प्लाविदो ददिना तदक अर्जुनः सर्वलोकान् वै गृहीत्वा निर्गतस्तदा कृष्णपत्न्यास्तदा मार्गे चौराभीष्वैश्च लुण्ठिताः धनं सर्वं गृहीतं च निस्तेर्जार्जुनो भवत् इन्द्रप्रस्थे समागत्य वज्रो राजा कृतस्तदा अनिरुद्धः सुदो नाम्ना पार्थेनामिद तेजसा व्यासाय कदिदं दुःखं तेनोक्तोऽसौ महारथः पुनर्यदा हरिस्त्वं च भवितासि महामते तदा तेजस्तवात्युग्रं भविष्यति पुनर्युगे तच्छ्रुत्वा वचनं पार्थो गत्वा नागपुरेऽर्जुनः दुःखितो धर्मराजानं वृत्तान्तं सर्वब्रह्मब्रवीत् देहत्यागं हरे श्रुत्वा यादवानां क्षयं तदा गमनाय मदिं चक्रे राजा हैमाचलं प्रति षट्त्रिंशद्वार्षिकं राज्ये स्थापयित्वोत्तरासुदं निर्जगामवनं राजा द्रौपद्या भ्रातृभिः सह षट्त्रिंशच्चैव वर्षाणि कृत्वा राज्यं जगास्वये गत्वा हिमाचले षष्ठे जगुप्राणान् प्रधासुदाः परीक्षितभिराजर्षि प्रजा सर्वासु धार्मिकः अबालयच्चग्राजेन्द्रः षष्टिवर्षाण्यतन्त्रितः बभूव मृगयाशीलो जगाम च वनं महत् विद्धं मृगं विचिन्वानो मध्याग्ने भूपति स्वयं त्रिषित्तश्च परिश्रान्तः क्षुधितच्छोत्तरासुतः राजा कर्मेण सन्तप्तो ददर्श मुनिमन्दिके ध्याने स्थितं मुनिं राजा जलं पप्रच्छ चादुरः नोवाच किञ्चिन्मौनस्त चुकोप नृपतिस्तदा मृदं सर्पं तदादाय धनुष्कोड्यात्रिशातुरः कलिनाविष्टचित्तस्तु कण्डे तस्यन्यवेशयत् आरोपिते तदा सर्पे नोवाच मुनिसत्तमः न चचालसमाधिस्थो राजापि स्वगृहं गतः तस्य पुत्रोऽधि तेजस्वी गविजातो महातपाक महाशातो दशुश्राव क्रीडमाणो वनान्तिके मित्राण्याहुश्च तत्पुत्रं पितुः कण्ठे तवाधुना लम्बितो स्त्रीमृतः सर्प केनापीति मुनीश्वरः तेषां तद्वचनं श्रुत्वा शुकोपादिश्चयं तदा शशाप नृपतिं क्रुद्धो गृहीत्वा शूकरे जलं पितुः कण्डेद्यमे येन विनिक्षिप्तो मृदो गरगः तक्षकः सप्तरात्रेण तं दंशेत् पापपुरुषं मुने शिष्योदराजानं समुपेत्य गृहे स्थितं शापं निवेदयामास मुनिपुत्रेण चार्पितम् अभिमन्युः सुतः श्रुत्वा शापं दत्तं द्विजेन वै अनिवार्यं च विज्ञाय मन्त्रिवृद्धानुवाचक सप्तोऽहं द्विजरूपेण मम देशाद संशयं किं विधेयं मया मात्या उभायश्चिन्त्यतामिह मृत्युः किलानिवार्योऽसौ वदन्ति वेदवादिनः यज्ञस्तावै शास्त्रोक्तः कर्तव्यः सर्वदा बुधैः उभायवादिनः केचित् प्रवदन्ति मनीषिणः विघ्नोपायेन सिद्ध्यन्ति कार्याणि नेदरस्य च मणिमन्त्रौषधीनां वै प्रभावा खलु दुर्विधः न भवेदिति किं तैस्तु मणिमद्भिः सुसाधितैः सर्पदष्टो पुरा भार्या मुने सञ्जीवितामृतां
दत्त्वार्थमायुषस्तेन मुनिना सा वराप्सरा भवत्तव्येन विश्वासः कर्तव्यः सर्वदा बुधैः प्रत्यक्षं तत्तदृष्टान्तं पश्यन्तु सजीवा किल दिवि कोऽपि पृथिव्यां वा दृश्यते पुरुषः क्वचित् दैवे मदिं समादाय यस्तिष्ठेतु निरुद्यमः विरक्तस्तु यदिर्भुक्त्वा भिक्षार्थं यादि सर्वदा गृहस्थानां गृहे कामम् आहूतो वादनवान्यदा यदृच्छयोपपन्नं च क्षिप्तं केनाभिवामुखे उद्यमेन विना च स्यात् उदरे संविशेत् कथं प्रयत्नच्छोद्यमे कार्यो यदा सिद्धिं न यादि चेत् तदा देवं स्थितं चेदि चित्तमालम्बयेद्बुधः मन्त्रिण ऊचुः को मुनिर्येण दत्त्वार्थम् आयुषो जीविता प्रिया कथं मृदा महाराज तन्नो ब्रूहि सविस्तरं राजोवाच भृगोर्भार्या वरारोहा पुलोमा नाम सुन्दरी तस्यां चुच्यवनो नाम मुनिर्जातोऽति विश्रुतः च्यवन्नस्य च शर्यातेः सुकन्या नाम सुन्दरी तस्यां जज्ञे सुतः श्रीमान् प्रमतिर्नाम विश्रुतः प्रमतेस्तु प्रिया भार्या प्रतापी नाम विश्रुता रुरुर्नाम सुतो जात ततः परमतापसः तस्मिंश्च समये कश्चित् स्थूलकेशश्च विश्रुतः बभुवत्तपसा युक्तो धर्मात्मा सत्यसम्मतः एतस्मिन्नन्तरे मान्या मेनका च पराप्सरा क्रीडां चक्रे नदीतीरे त्रिषु लोकेषु सुन्दरी गर्भं विश्वावसो प्राप्य निर्गता वरवर्णिनी स्थूलकेशाश्रमे गत्वा विससर्ज वराप्सराः कन्यकां च नदीतीरे त्रिषु लेकेषु सुन्दरी दृष्ट्वा नादां तदा कन्यां जग्राक मुनिसत्तमः पुपोष स्थूलकेशस्तु नाम्ना चक्रे प्रमद्वरां सा काले यौवनं प्राप्ता सर्वलक्षणसंयुधा रुरुर्दृष्ट्वा ततां बालां कामबाणार्दितो ह्यभूत् इति श्रीमद्देवी भागवते द्वितीयस्कन्धे अष्टमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन्